देवी क्षमापन स्तोत्रम्। अपराधसहस्राणि क्रियन्ते हरनिसमया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वरी। आवाहनं न जानामि न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। अपराधशतं कृत्वा जगदम्बेति चोच्चरे यां गतिं समवाप्नोति न तां ब्रह्मदायः सुरा। सापराधोऽस्मि शरणं प्राप्तस्त्वा जगदम्बिके इदानीं मनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानाद्विस्मृते भ्रान्त्या यन्योनमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। कामेश्वरी जगन्माता सच्चिदानन्दविग्रहे गृहाणार्चामि मां प्रीत्या प्रसीद परमेश्वरी। गुह्याति गुह्य गोप्तृत्वं गृहाणात् समत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादात् सुरेश्वरी। अपराधसहस्राणि क्रियन्ते हरनिसमया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वरी। आवाहनं न जानामि न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। अपराधशतं कृत्वा जगदम्बेति चोच्चरे यां गतिं समवाप्नोति न तां ब्रह्मदायः सुरा। सापराधोऽस्मि शरणं प्राप्तस्त्वा जगदम्बिके इदानीं मनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानाद्विस्मृते भ्रान्त्या यन्योनमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। कामेश्वरी जगन्माता सच्चिदानन्दविग्रहे गृहाणार्चामि मां प्रीत्या प्रसीद परमेश्वरी। गुह्याति गुह्य गोप्तृत्वं गृहाणात् समत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादात् सुरेश्वरी। अपराधसहस्राणि क्रियन्ते हरनिसमया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वरी। आवाहनं न जानामि न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। अपराधशतं कृत्वा जगदम्बेति चोच्चरे यां गतिं समवाप्नोति न तां ब्रह्मदायः सुरा। सापराधोऽस्मि शरणं प्राप्तस्त्वा जगदम्बिके इदानीं मनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानाद्विस्मृते भ्रान्त्या यन्योनमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। कामेश्वरी जगन्माता सच्चिदानन्दविग्रहे गृहाणार्चामि मां प्रीत्या प्रसीद परमेश्वरी। गुह्याति गुह्य गोप्तृत्वं गृहाणात् समत्कृतं जपं सिद्धिर्भवतु मे देवी। त्वत्प्रसादात् सुरेश्वरी। अपराधसहस्राणि क्रियन्ते हरनिसं मया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वरी। आवाहनं न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। अपराधशतं कृत्वा जगदम्बेति चोच्चरे यां गतिं समवाप्नोति न तां ब्रह्मदायः सुरा। सापराधोऽस्मि शरणं प्राप्तस्त्वा जगदम्बिके इदानीं मनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानाद्विस्मृते भ्रान्त्या यन्योनमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। कामेश्वरी जगन्माता सच्चिदानन्दविग्रहे गृहाणार्चामि मां प्रीत्या प्रसीद परमेश्वरी। गुह्याति गुह्य गोप्तृत्वं गृहाणात् समत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादात् सुरेश्वरी। अपराधसहस्राणि क्रियन्ते हरनिसं मया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वरी। आवाहनं न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। अपराधशतं कृत्वा जगदम्बेति चोच्चरे यां गतिं समवाप्नोति न तां ब्रह्मदायः सुरा। सापराधोऽस्मि शरणं प्राप्तस्त्वा जगदम्बिके इदानीं मनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानाद्विस्मृते भ्रान्त्या यन्योनमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। कामेश्वरी जगन्माता सच्चिदानन्दविग्रहे गृहाणार्चामि मां प्रीत्या प्रसीद परमेश्वरी। गुह्याति गुह्य गोप्तृत्वं गृहाणात् समत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादात् सुरेश्वरी। अपराधसहस्राणि क्रियन्ते हरनिसं मया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वरी। आवाहनं न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। अपराधशतं कृत्वा जगदम्बेति चोच्चरे यां गतिं समवाप्नोति न तां ब्रह्मदायः सुरा। सापराधोऽस्मि शरणं प्राप्तस्त्वा जगदम्बिके इदानीं मनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानाद्विस्मृते भ्रान्त्या यन्योनमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। कामेश्वरी जगन्माता सच्चिदानन्दविग्रहे गृहाणार्चामि मां प्रीत्या प्रसीद परमेश्वरी। गुह्याति गुह्य गोप्तृत्वं गृहाणात् समत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादात् सुरेश्वरी। अपराधसहस्राणि क्रियन्ते हरनिशं मया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वरी। आवाहनं न जानामि न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। अपराधशतं कृत्वा जगदम्बेति चोच्चरे यां गतिं समवाप्नोति न तां ब्रह्मदायः सुरा। सापराधोऽस्मि शरणं प्राप्तस्त्वा जगदम्बिके इदानीं मनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानाद्विस्मृते भ्रान्त्या यन्योनमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। कामेश्वरी जगन्माता सच्चिदानन्दविग्रहे गृहाणार्चामि मां प्रीत्या प्रसीद परमेश्वरी। गुह्याति गुह्यगोप्त्री त्वं गृहाणात् समत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादात् सुरेश्वरी।